श्रीगुरुभ्यो नमः। तत्र सर्वैः प्रश्नाः करणीयाः। अवादतोषितविश्वेशं धर्ममार्गप्रवर्तकं वन्दे श्रीहरिहरानन्दं करपात्रं जगद्गुरुम्। अत्र अधुना अस्यां समायोजितायां त्रयोदशी सभायां विराजमानान् गुरुचरणान् प्रणम्य समुपस्थितान् विदुषः प्रणम्य अभिवन्द्य च तत्र सिद्धान्तकौमुद्यान् वैयाकरणसिद्धान्तकौमुद्यान् तावत् स्त्रीप्रत्ययप्रकरणे ङीशः प्रकरणे तावत् अन्यतमं तत्र शास्त्रं भवति वोतो गुणवचनादिति। तच्छास्त्रमादाय अत्र वक्तुम् उपक्रमेति। तत्र भवति अस्माकं वोतो गुणवचनादिति त्रिपदात्मकं शास्त्रविदं भवति। वा उतः गुणवचनादिति। अत्र वा इति अव्ययपदं भवति। उतः इति पञ्चम्येकवचनान्तं पदं। गुणं वक्ति इति गुणवचनः, तस्मात् गुणवचनादिति पञ्चम्येकवचनान्तं पदं भवति। अत्र उतः इति प्रातिपदिकादित्यस्य अधिकारः। एवञ्च गुणवाचकाभिन्नं यत् प्रातिपदिकं तस्मिन्नेव उतः इति विशेषणात् तदन्तविधिना उदन्तात् गुणवाचिनो वा ङीप् स्यात् इति मूले दीक्षितैः उक्तमस्ति। इदञ्च शास्त्रं ङीष् विधायकं ङीप् विधायकं वा भवतु इत्यस्मिन् विषये बालमनोरमाम् अनुसृत्य उच्यते। ङीष् इति तु नानुवर्तते। कुतः? गुणवचनात् ङीवाद्युदात्तार्थः इति वार्तिकादिति भावः इति पंक्तिः तत्र आचार्येण उक्ता अस्ति। एवञ्च मूलानुसारेण अपि ङीप् विधायकमिदम् इति इदानीम् उच्यते। शास्त्रस्य उदाहरणं भवति अस्माकं मृद्वी इति। उदन्त गुणवाचकम् अत्र प्रातिपदिकं मृदु इति। तस्मात् अनेन शास्त्रेण उदन्तात् गुणवाचिनः विकल्पेन ङीपि अनुबन्धलोपे यणि च कृते मृद्वी इति रूपं, विकल्पपक्षे च मृदुः इति। अत्र सूत्रे मुख्यतः विचारः वोतो गुणवचनात् घटकस्य गुणवचनादिति पदस्य तत्रापि घटकतया गुण इति शब्दः। तेन गुणशब्देन कः अर्थः ग्राह्यः इति चेत् तत्र उच्यते व्याकरणशास्त्रे या प्रसिद्धा गुणसंज्ञा सा गुणसंज्ञकाः ये भवन्ति ते अत्र गृहीतव्याः वा इति चेत् तत्र उक्तम् अदेङ् रूपः गुणः अत्र न स्वीकर्तुं शक्यते। कुतः? उतः इति विशेषणात् वचनग्रहणाच्च इति। तादृशं प्रातिपदिकं गुणवाचकं यदि अदेङ् नाम गुणः इत्यनेन अदेङ् रूपः गृह्यते चेत् तदेव विरोधो भवति। तो तादृश उदन्तं गुणवाचकं प्रातिपदिकं न मिलति इति कृत्वा यदि गुणपदेन अदेङ्गः ग्रहणं स्यात् तर्हि। एवञ्च वचनग्रहणादित्यपि उक्तमस्ति। इत्युक्ते तच्च प्रातिपदिकं गुणस्य वाचकं स्यात्, परन्तु यदि अदेङ् इत्यस्य ग्रहणं भवति तर्हि कथम् अदेङ्गः वाचकं प्रातिपदिकं न मिलति इति कृत्वा उतः इति विशेषणात् वचनग्रहणाच्च अदेङ् रूपः गुणः अत्र न गृह्यते इति। पुनः अत्र कश्चन वदति गुण इति पदेन विशेषणमात्रं ग्राह्यं वा तदेव गौणरूपं वा ग्राह्यम् इति उच्यते चेत् तदपि न वक्तुं शक्यते। कुतः? आखुर्द्रव्यमित्यादौ अतिप्रसङ्गः स्यात् इति उक्तमस्ति। यतो हि अग्रे उक्तं पदकृत्यावसरे आखोस्तु नाम आखोस्तु जातिविशिष्टद्रव्यवाचित्वात् तादृश
विशेषणमात्रं नाम विशेषणरूपमत्र आँखु इति भवति तदानीम् आँखोः अपि ङीपि सति कापि आख्वीति कापि अनिष्टरूपापत्तिः भवति न उच्यते न यदि गुणपदेन विशेषणमात्रं गौण परं यदि गुण इति गौणार्थः क्रियते चेत् तत्र आँखोस्तु आँखुरिति उदाहरणं तत्तु अस्ति तत्र उक्तम् आँखोस्तु जातिविशिष्टद्रव्यवाचित्वात् तत्र तादृश विशेषण नाम गौणरूपं यदि गौणार्थः तस्य भवति तदानीं तस्मादपि ङीपः प्रसङ्गो भविष्यति इति कृत्वा तादृशगौणार्थः अपि न स्वीकर्तुं शक्यते अतः कः स्पष्टं न जातं तत्र आँखुः कस्य नामस्ति मूषिका तत्र आँखु इत्यत्र जातविशिष्टं बोधकं द्रव्यं तद् जातविशिष्टबोधकं द्रव्यबोधकम् इदं पदम् आँखु इति पदं तदानीम् इदानीं किं कथयति अत्र यदि विशेषणमात्रं गृह्यते चेत् तर्हि कुत्र विशेषणं कर्तव्यमस्ति आखुर्द्रव्यं आखुद्रव्यं तदेव आखुर्द्रव्यम् इत्यादौ अतिप्रसङ्गः स्यात् इति उक्तम् अतः द्रव्ये इदानीम् विशेषणं गौडं जातम् अतः इदानीम् अन्यत्र विशेषणत्वात् उवर्णान्तत्वात् गुणवाचकत्वात् गौणार्थकत्वात् अस्ति जातिविशिष्टबोधकम् अस्ति यथा अस्माकं अस्य यदा अग्रे तदेव आखुर्द्रव्यं तदेव गौणार्थकः आगतः किन्तु अस्य इदानीमपि किं वदति इदानीं विशेषणमात्रं किं वदति जातिं वदति वा जातिविशिष्टं द्रव्यं ब्रूते जातिविशिष्टं तु ब्रूते एतावता किमागतं यथा तत्र मीमांसकाः जातीयपद अर्थः इदानीं जात्यर्थं विहाय किं करोति जाति इतरम् अर्थं जातितरम् अर्थं ब्रूते द्रव्यं ब्रूते इति कृत्वा कथयति द्रव्ये विशेषणत्वात् उवर्णान्तकत्वात् गुणवाचकत्वात् प्रातिपदिकत्वात् किं स्यात् गुणपदेन गौणं विशेषणमिति तदेव विशेषणपक्षे अतिव्याप्तिदोषः मृदु इत्यत्र भवति चिन्ता नास्ति परन्तु अत्र अतिव्याप्तिदोषः तत्र अतिव्याप्ति मृदुः सिद्ध्यति अत्र पक्षे सिद्ध्यति तत् चिन्ता नास्ति मृदु तु गुणः तदा द्रव्यविशेषणमेव भवति चिन्ता नास्ति तो अग्रे विशेषणमेव भवति अस्माकं किमस्ति तत्र असम्भवात् तत्र न गच्छति तदेव इत्यत्र असम्भवात् तत्र असम्भवात् न गतम् इदानीं तत्र गुणवाचकत्वेन गौणार्थ अव्याप्तिर्नास्ति इदानीम् अतिव्याप्तिः गौणे अग्रे आगमिष्यति यदा मृदुपट्वादिशब्दानां कथं ङीप् स्यात् इति चेत् तत्र उक्तम् अन्वर्थसंज्ञया गुणोपसर्जनद्रव्यवाचित्वादेव तदेव नाम ग्राह्यमस्ति अन्ते अनेन नाम सिद्धान्ततया गुणोपसर्जनद्रव्यवाचकत्वमेव कर्तव्यं गुणवचन इति पदेन अत एव द्रव्यमेव ब्रूते अत्र गुणसंज्ञकेन यत्र तत्र आगच्छति न तृतीया गुणवत्ता ग्राह्यो न ग्राह्य नहीं तत्रापि गुणोपसर्जन द्रव्यमेव ब्रूते खलु तत्र संख्या इदं द्रव्येण आगच्छति तत्तु न ग्राह्यं तन्न ग्राह्यं नाम तत्र ते उक्तं गुण इति शब्देन केवलं धर्मः विवक्षितः पुनः गुणोपसर्जनद्रव्यवाचकः शब्दः गृह्यते इति उक्तं तत्र तत्तु सदा अत्रापि गुणम् उक्तवान् इति गुणवचनात् गुणं तवता गुणवचनं अत्र तथा नास्ति तर्हि विशेषणमात्रपरमित्यपि न वक्तुं शक्यते इति कृत्वा अस्माकं भगवद्भिः भाष्यकारैः प्रोक्तं यल्लक्षणं तत्र श्लोकवार्तिकेन वा एकेन श्लोकेन तत्र आवश्यकं भवेत् तत्र भवितव्यम् अवश्यमेव तदेव अत्र निर्दुष्टत्वेन स्वीकर्तव्यं तच्च लक्षणम् उक्तं बालमनोरमायां तावत् सत्त्वे निवसते पैति पृथग्जातिषु दृश्यते आधेयश्च क्रियाजश्च सो सत्त्वप्रकृतिर्गुणः इति अत्र निष्कृष्टं लक्षणं तु तावत्
जातिभिन्नत्वे सति क्रियाभिन्नत्वे सति द्रव्यभिन्नत्वे सति एवञ्च अग्रे विशेषपदार्थे अभावपदार्थे च अतिव्याप्तिर्भविष्यति तर्हि अग्रे तत्र उच्यते विशेषभिन्नत्वे सति समवेतत्वम् अभावात् निरासाय समवेतत्वं गुणस्य लक्षणमिति अन्तिमे तावत् वक्तव्यमस्ति। समवेतत्वं यदा उच्यते चेत् अभावादिषु विशेष अभावादिषु समवेतत्वं तु समवायेन कुत्रचित् समन्वयः समवेतत्वं समवायसम्बन्धत्वं तर्हि समवेत जातिरपि अस्ति गुणवाचकत्वं न जातौ गच्छति अवयविनि गच्छति गुणे गच्छति चिन्ता नास्ति गुणगुणिनो अवयव अग्रे जातिव्यक्ति यदा घटः अपि कपाले केन समवेतं वर्तते तत्रापि समवेतं गुणः इति उच्यते। तर्हि समवेता अवयवी समवेता तत्र जाति तत्रापि तस्य लक्षणं गच्छति गुणस्य केवलं किमुच्यते भिन्नत्वं विशेषभिन्नत्वं तर्हि अभावे अपि गच्छति समवेतत्वं विशेषभिन्नत्वं। तर्हि अत्र सत्त्वे निविशते इति अस्य किं तात्पर्यमिति चेत् तत्र उच्यते सत्त्वे निविशते इति। सत्त्वे निविशते इत्युक्ते सत्त्वम् इत्युक्ते द्रव्यं समवायी कारणं तस्मिन् सत्त्वे द्रव्ये समवायी कारणे निविशते इत्युक्ते समवैति समवायेन सम्बन्धेन यः तिष्ठति स एव गुणः इति। एवञ्च व्याख्यानात् तत्र यः समवायसम्बन्धेन द्रव्यमात्रे नाम द्रव्ये एव तिष्ठति इति कृत्वा व्याख्यानात् मात्रपदस्य अध्याहारात् तत्र किं वक्तव्यं सत्त्वे निविशते इत्युक्ते द्रव्यमात्रसमवेतत्वमिति। द्रव्यमात्रसमवेतत्वं गुणस्य लक्षणमिति वक्तव्यं सत्त्वे निविशते पैति। तत्र यदि केवलं द्रव्यसमवेतत्वं गुणस्य लक्षणमिति उच्यते चेत् मातृपदं न दीयते तदानीं को दोषः द्रव्यत्वे अतिव्याप्तिः स्यात्। कुतः द्रव्यत्वस्य समवायसम्बन्धेन द्रव्यमात्रवृत्तित्वात् द्रव्येतरवृत्तित्वाभावात् तस्य द्रव्यसमवेतत्वमस्ति एव इति कृत्वा नाम सत्ता जातेः वक्तव्यं क्षम्यतां सत्ता जातेः व्यावृत्तिः करणीया। तत्र उक्तं मात्रपदात् सत्ता जातिर्व्यवच्छेदः कुतः यदा मात्रपदं न दीयते तदानीं सत्ता जातिरपि समवायेन द्रव्ये तिष्ठति। यदा मात्रपदं दीयते तदानीं तस्याः सत्ता जातेः द्रव्यगुणक्रियावृत्तित्वात् द्रव्यमात्रवृत्तित्वाभावात् सत्ता जातेः तत्र व्यावृत्तिः। अतः सत्ता जातौ तत्र अतिव्याप्तिः यदा मात्रपदं न दीयते। अतः न तत्र त्रुट्या मया उक्तं द्रव्यत्व जातौ अस्ति चिन्ता नास्ति द्रव्ये द्रव्यत्वं तिष्ठति अग्रे अपैति इत्यनेन ततः मात्रपदेन केवलं कस्य सत्ता जाते तत् त्रुट्या उक्तं तत् सत्ता जाते वक्तव्यं गच्छति अपैति इति अग्रे निवेष्टव्यम् अपैति आगमिष्यति तद् अपैति द्रव्यत्वं कदापि न अपैति गुणः अपैति एव। तर्हि तत्र मात्रपदात् सत्ता जातेः व्यावृत्तिः अतः द्रव्यमात्रसमवेतत्वं गुणस्य लक्षणमिति एवमुच्यमाने सत्ता जातौ अतिव्याप्तिर्नास्ति। परन्तु पुनः द्रव्यमात्रसमवेतत्वं गुणस्य लक्षणम् एवमुच्यमानेपि इदानीं द्रव्यत्वे अतिव्याप्तिः स्यात्। कुतः अस्माकं यद् द्रव्यत्वं समवायेन स्वाश्रये द्रव्ये एव तिष्ठति इति कृत्वा द्रव्यमात्रसमवेतत्वं तस्य अस्ति इति कृत्वा इदानीं द्रव्यमात्रसमवेतत्वम् इदं गुणस्य लक्षणं द्रव्यत्वे गतम् अलक्ष्ये लक्षणगमनात् पुनः अतिव्याप्तिः। अतः तादृशस्याः अतिव्याप्तेः वारणाय सत्त्वे निविशते अपैति इति वक्तव्यम्। अपैति इत्यस्य तात्पर्यं तत्र उक्तं टीकायां कतिपयद्रव्येभ्यो अपगच्छति इति। अत्र अर्थात् सैव गुणः कुत्रचित् कस्मिन् द्रव्ये तिष्ठति कुत्रचित् कस्मिन् द्रव्ये न तिष्ठति इति तात्पर्यमस्ति। यथा गन्धः पृथिव्यां तिष्ठति वायौ पृथ्वीतरेषु न तिष्ठति अपैति एव कतिपयद्रव्येभ्यः अपगच्छति। पृथ्वीतरेषु द्रव्यत्वं यदा
रूपं कुत्र तिष्ठति? किन्तु रूपं कुत्र तिष्ठति? द्रव्येषु रूपं कस्मिन् द्रव्ये तिष्ठति रूपं? जल तेजो वृत्ति इदानीं तत्रापि सप्तविधं कुत्र तिष्ठति? यदा सप्तरूपवत्वं पृथिव्याः लक्षणम्। अत्र किन्तु द्रव्ये सर्वेषु द्रव्येषु गुणस्तिष्ठति समवायसम्बन्धे। अत्र तु न क्लेशः। तर्हि कुत्रापि द्रव्येषु गुणाः न अपगच्छन्ति, नाम सर्वत्र तिष्ठन्ति एव द्रव्येषु। तत्र कश्चन गुणः द्रव्ये तिष्ठत्येव, एवं परन्तु अत्र किं लक्षितमस्ति? कश्चन गुणः कुत्रचित् कश्चन गुणः कुत्रचित् न तिष्ठति। यथा अस्माकं गुणविशेषस्य स्वभावः तथा भवति। गुणविशेषस्य किन्तु गुणास्तिष्ठन्ति द्रव्ये अवश्यं तिष्ठन्ति। क्षणमेव अस्ति गुणाश्रयत्वं, परन्तु उत्पन्नं द्रव्यं क्षणं निर्गुणं नित्यं तिष्ठति। तर्हि अप इति अंशेन कथम्? अपे तात्पर्ये एतावदेव, एकः गुणः एकत्र तर्हि अन्यत्र न उपलभ्यते इति अभिप्रायेण अपयति। गुणः तु द्रव्ये तिष्ठत्येव, यतोहि गुणाश्रयमन्तरा द्रव्यस्य लक्षणेन न सम्भवति। गुणाश्रयं द्रव्यस्य लक्षणं, गुणाश्रयः द्रव्यं, क्रियाश्रयः द्रव्यम्, एवं द्रव्यत्वजात्याश्रयः द्रव्यम्, आश्रयः पुल्लिङ्गः इति कृत्वा भवति। तत्र भवत्येव गुणः कश्चन तिष्ठत्येव, अत्र न सन्देहः। तत्र कश्चन गुणविशेषः तत्र अपि गच्छति। एकः तिष्ठता काले संयोगादयः तिष्ठन्ति, परन्तु रूपादयः न भवन्ति। आत्मनि क्रोधादयः सन्ति, परन्तु केन सन्ति? रूपादयः न सन्ति। एतावता अपगच्छन्ति तात्पर्ये। आदिक्षणे विनष्टक्षणे अपि न तिष्ठन्ति। हाँ, तर्हि तत्र जागरलक्षणं कर्तव्यं। एकत्र गृहः उक्तं कदाचित् चित्सुखी तत्त्व प्रतीतिकायां कदाचित् गुणाधिकरणं गुणात्यन्ताभावाधिकरणं न भवति। भिन्नं तदेव जाति घटिलक्षणवदस्ति। अस्ति, किन्तु तैः जातिलक्षणं न स्वीक्रियते। कदाचित् प्रारम्भे एव कथितं गुणात्यन्ताभावप्रतियोगी न भवति। न भवति, यतोहि कदाचित् गुणः इदानीं द्वितीयादिक्षणेषु गुणाः आगमिष्यन्ति चेत् द्रव्ये गुणात्यन्ताभावो नास्ति। प्राग्भावः भवेत् न, परन्तु गुणात्यन्ताभावो नास्ति। कदाचित् तेषां मतेन तत्र मीमांसकैः यथा उच्यते। तत्र अस्य अपैतित्यस्य उदाहरणं तत्पूर्वीकार्ये युक्तं तत्र पीतायां जातायां फलादेः नीलताप्ता ऐति इति तत्र उदाहरणम्। उदाहरणं किं भवति? यथा अस्माकम् आम्रफलम् अस्ति, पूर्वं किमस्ति अस्माकं तत्र कीदृशं हरित पीडितां गच्छति, अतः एतावता अपैति किमपगतं? हरितम् अपगतं। किमागतं? पीतं तत्र आगतं। पीतः गुणः तत्र आगतः, हरितगुणः तत्र गतः, अतः अपैति। एतावत् किं तात्पर्यमस्ति? सदा न तिष्ठति, कदाचित् आगच्छति, कदाचित् गच्छति। द्रव्ये तु गुणः एव भवत्येव, अन्यत्र कुत्र गुणस्य स्थितिरेव नास्ति। द्रव्यं विहाय गुणः कुत्रापि न राजते। तर्हि किमागतं? सत्त्वे निविशते अपैति, अतः द्रव्यमात्रवृत्तित्वे सति अपैति तत्त्वं गुणस्य लक्षणमिति उच्यमाने। नास्ति तत्र द्रव्यत्वे अतिव्याप्तिरिति उच्यते। तत्र किम् उक्तं? कुतः नातिव्याप्तिरिति चेत् तस्य द्रव्यत्वस्य सर्वद्रव्यवृत्तित्वात् नातिव्याप्तिरिति उक्तमस्ति। पुनः द्रव्यमात्रवृत्तित्वे सति अपैति विशिष्टत्वं गुणस्य लक्षणमेवम् उच्यमानेपि गोत्वे अतिव्याप्तिः स्यात्। कथमिति चेत् अस्माकं गोत्वं समवायेन केवलं स्वाश्रयेषु गोषु एव तिष्ठति। एवञ्च अपैति इत्युक्ते नाम गोभिन्न अश्वादेः अपैत्यपि गोत्वाश्रय इतरेषु न वर्तते। गोत्वाश्रय इतरेषु अश्वादिषु गोत्वं नास्ति इति कृत्वा
द्रव्यमात्रसमवेतत्वमपि अस्ति अपैति विशिष्टत्वमपि अस्ति इति कृत्वा इदं गुणस्य लक्षणं गोत्वे गतम्। अतः गोत्वे अतिव्याप्तिः स्यात् कथं तस्य वारणं स्यात् इति चेत् उक्तं तत्र पृथक् जातिषु दृश्यते इति। पृथक् इत्युक्ते भिन्नाः जातयः येषाम् अन्यपदार्थः द्रव्यमिति इत्युक्ते भिन्नजातीयद्रव्यवृत्तित्वं तत्र वक्तव्यम्। एवमुच्यमाने कथं न दोषः नाम द्रव्यमात्रवृत्तित्वमपि अस्ति अपैति विशिष्टत्वमपि अस्ति। इदानीं भिन्नद्रव्यवृत्तित्वं भिन्नजातीयद्रव्यवृत्तित्वं स्यात्। इदानीं गोत्वजातीयः तर्हि गोत्वजातीयेषु सर्वास्वपि गोषु गोत्वं तिष्ठति, नास्ति चिन्ता। गोत्वभिन्नजातीयेषु अश्वादिषु गोत्वं न तिष्ठति। अथवा तदेव घटपटादिषु घटत्वजातीयः घटः पटः तेषु गुणः तिष्ठति। गुणस्तु तिष्ठति, तत्र गोत्वं न तिष्ठति। अतः द्रव्यमात्रवृत्तित्वेपि अपैति विशिष्टत्वेपि पृथक् जातिषु दृश्यते इति घटकत्वस्य अभावात् तत्र लक्षणस्य अतिव्याप्तिर्नास्ति इति वक्तव्यम्। अतः इदानीं गोत्वे अतिव्याप्तेः वारणात् किम् आगतं लक्षणं? द्रव्यमात्रवृत्तित्वे सति अपैति विशिष्टत्वे सति भिन्नजातीयद्रव्यवृत्तित्वं गुणस्य लक्षणमिति आगतमस्ति। तत्र पुनः अग्रे किम् उक्तम्? अनेन पूर्वार्धेन श्लोकस्य पूर्वार्धेन सर्वस्याः अपि जातेः व्यवच्छेदः व्यावृत्तिः भवति। पुनः उच्यते अत एव अग्रे लक्षणे जातिभिन्नत्वम् इति एतावता नाम वक्तव्यम् आगतमस्ति, लक्षणे आगतम्। पुनः उक्तं तत्र एवमुच्यमानेऽपि क्रियायामति व्याप्तिः स्यात्। कथमिति चेत् पुनः क्रियायाः द्रव्यमात्रवृत्तित्वात् कुत्रचित् क्रिया भवति न भवति इति कृत्वा अपैति विशिष्टत्वमपि अस्ति। एवञ्च सर्वत्रापि भिन्न कुत्र क्रिया तिष्ठति केषु द्रव्येषु केषु द्रव्ये तरसङ्ग्रहः अधीतः अधीता न अधीता अधीतः तर्हि कथं क्रिया कुत्र तिष्ठति केषु द्रव्येषु क्रिया तिष्ठति विभुद्रव्येषु आत्मनि आकाशे काले दिक्षु कुत्र तिष्ठति तर्हि पृथिव्यां जले तेजसे तेजः तेजसी तेजांसि तेजसी अग्रे वायौ वायौ नहीं वायौ तर्हि क्रियायामपि व्याप्तेः वारणाय तत्र उक्तम् आधेयश्च क्रियायश्च इति। आधेयः इत्युक्ते आधीयते उत्पाद्यते इति आधेयः इत्युक्ते उत्पाद्यः इत्युक्ते अनित्यः। एवञ्च अक्रियाजः इत्युक्ते अनुत्पाद्यः इत्युक्ते नित्यः। तर्हि तत्र किमुक्तम् नाम आधेयश्च क्रियाजश्च इत्यनेन किं वक्तव्यम्? उत्पाद्यत्वानुत्पाद्यत्वाभ्याम् उत्पाद्यत्वानुत्पाद्यत्वं तत्र वक्तव्यम् इत्युक्ते नित्यानित्यत्वं तत्र वक्तव्यं। नित्यगुणः प्रतिष्ठन्ति ईश्वरस्य इच्छा कृति ज्ञान इति नित्यं। तर्हि सैव गुणः यदा तदेव नित्यद्रव्यं यदा आश्रयो भवति तदानीं तदेव नित्यत्वं न नास्ति आकाशे शब्दः नित्यः अस्ति नाम नित्यगतानां न तथा नास्ति नित्यगतं आकाशे नित्यः अस्ति तत्र अशब्दः नित्यः परन्तु तथा पङ्क्ति तत्र नित्यगतानां नित्यत्वं यथा पृथिव्यां सर्वं पाकजं सर्वमनित्यम् अन्यत्र नित्यगतं नित्यं परमाणुषु नित्यगतं नित्यम् अन्यत्र न वक्तव्यम् आकाशे नित्यगतं नित्यं परमाणुषु अन्यत्र परमाणुषु नित्यगतं नित्यमस्ति परमाणुषु अन्यत्र तु नित्यमेव अस्ति आकाशे शब्दः नित्यः पृथ्वीं विहाय अन्यत्र परमाणुषु नित्यगतं नित्यम् एवमस्ति नित्यगतं नित्यम् एवं वदन्ति भ्रमा जायते आकाशः नित्यः शब्दो नित्यः नास्ति
अतः एवं नियमः नास्ति आश्रयः नित्यः तर्हि आधेयः अपि नित्यः स्यात्। यथा नैयायिकमते आत्मनि सुख दुःखं नित्यं वा अनित्यं वा अनित्यं ज्ञानादिकम् अनित्यं तर्हि नित्यगतं नित्यम् अनित्यगतम् अनित्यं तात्पर्यं केवलमस्ति परमाणु पृथिव्याः परमाणु तु अनित्यमेव पाकजम् अन्यत्र तु अपाकजं नित्यं लिखितमस्ति यद् अपाकजं तद् नित्यं तत्र परमाणु एवं तात्पर्यं तत्र ग्रन्थस्य नित्यगतं नित्यम् अनित्यगतम् अनित्यम् इति बहु प्रसिद्धम् अस्ति बहुभिः उच्यते पण्डितैरपि उच्यते मन्यमानैः एवम् अतः तत्र क्रिया नाम उत्पाद्यत्वम् इत्युक्ते अनित्यत्वमपि स्यात् नित्यत्वमपि स्यात् अनुत्पाद्यत्वेन परन्तु तत्र उक्तं क्रियायाः सर्वस्यापि उत्पाद्यत्वादेव इत्युक्ते अनित्यत्वादेव तस्य द्वैविध्यं नास्ति केवलम् अनित्यत्वम् उत्पाद्यत्वमेव अस्ति अनुत्पाद्यत्वं नित्यत्वं नास्ति इति कृत्वा द्वैविध्याभावात् नाम आधेयत्वेपि अक्रियाजत्वं नास्ति आधेयत्वं तु गच्छत्येव उत्पाद्यत्वात् अक्रियाजत्वम् अनुत्पाद्यत्वं नास्ति क्रियायाम् अतः पुनः तर्हि क्रियायामते व्याप्तिर्नास्ति तर्हि किमागतं द्रव्यमात्रवृत्तित्वे सति अपैतिविशिष्टत्वे सति भिन्नजातीयद्रव्यवृत्तित्वे सति नित्यत्वान्यतरत्वं विशिष्टत्वे सति विशिष्टत्वं गुणस्य लक्षणम् इति आगतं तर्हि पुनः एवम् उच्यमाने इदानीं द्रव्ये इदानीं अतिव्याप्तिः आदौ द्रव्यत्वे जातो वा इदानीं द्रव्ये अतिव्याप्तिः कथमिति चेत् द्रव्यमात्रवृत्तित्वं यथा एकं द्रव्यं घटः स च घटः स्वावयवेषु कपालद्वयेषु नाम तदेव घटावयवेषु कपालेषु समवायेन तिष्ठति अतः द्रव्यमात्रवृत्तित्वं तत्र उक्तम् असमवायिकारणसंयोगनाशे ततः अपैत्यपि पुनः पृथक् जातिषु दृश्यते इति पृथक् जातिषु दृश्यते गोत्वादयः न वर्तते पृथक् जातिषु दृश्यते पृथक् जातिः इदानीं पृथक् जातिः तत्र उक्तं विजातीयपार्थिवाद्यवयवेषु इदानीं तत्पात्रये तस्य तात्पर्यं पृथक् जातिः दृश्यते यथा घटात् कपालात् किं जातम् इदानीं घटः सम्पन्नः तथैव पृथिव्याः अन्ये अपि विकाराः भवन्ति किं भवति अन्ये अपि विकाराः भवन्ति तत्र न इदं राजते तत्र अतः किं तत् विजातीयपार्थिवाद्यवयवेषु विजातीयपार्थिवाद्यवयवेषु ओहो अथवा यदि यत्र अवयवः कदाचित् कश्चन घटः नील पीत आश्रय अवयवेन जातः तदेतावता अवयवः भिन्नः अतः तेषु अवयवेषु तिष्ठति अवगतः अथवा नाम घटावयवेषु अपि विजातीयपटत्व तथा तत्र न भिन्नजातिः दृश्यते लक्षणं गच्छेत् भिन्नजातिः नास्ति तत्र भिन्न केवलं तत्र घटः न वर्तते पटे इदानीं यत्र विलक्षण अवयवाः कश्चन रक्ताश्रय अवयवः कश्चन पीताश्रय अवयवः तेषु जायमानः घटः सः भिन्न जातीयाश्रयेषु विद्यते एवम् अतः विजातीयपार्थिवाद्यवयवेषु सत्त्वात् पृथक् जातिषु दृश्यते तत्त्वं नीलत्वं जाति तदाश्रयः पीतिः तदाश्रयः द्रव्यम् एवं क्रमेण तत्र सिद्धान्तलक्षणे आगतं यत्र अवच्छेदः तत्र स्वाश्रय आश्रय तत्र गुणवन्तः किं तत्र प्रयोगः जात्याश्रय जातित्वपर्यन्तम् अवधानं कृतम् एकं सिद्धान्तलक्षणे अस्ति उदाहरणम् एवञ्च तत्र द्रव्यस्य तदेव नित्यानित्यभेदेन द्वैविध्यमपि द्रव्यस्य अस्ति इति कृत्वा द्रव्यमात्रवृत्तित्वे विशिष्टत्वे सति भिन्नजातीयद्रव्यवृत्तित्वे सति नित्यानित्यतरत्वान्यतरत्व विशिष्टत्वे सति विशिष्टत्वम् इदं गुणस्य लक्षणं द्रव्ये इदानीं गतं द्रव्ये कार्यरूपे द्रव्ये गतम् इति कृत्वा द्रव्ये अतिव्याप्तेः वारणाय तत्र असत्वप्रकृतिः
साक्षात् असत्त्वप्रकृतिः इति इत्यस्य किं तात्पर्यम् अद्रव्यस्वभावः द्रव्यभिन्नमिति यावत् अतः तच्च स च पदार्थः द्रव्यभिन्नो यथा स्यादिति तात्पर्यम् अतः तेन द्रव्येपि अतिव्याप्तिर्नास्ति एवञ्च तत्र किमुक्तं तर्हि सर्वं तत्र किमुक्तं मात्रपदेन सत्ता जातेः व्यावृत्तिः तदेव अपैति इत्युक्ते अपैति इत्यनेन द्रव्यत्वे अतिव्याप्तेः वारणं पुनः पृथक् जातिषु दृश्यते इत्यनेन गोत्वजातौ तत्र अतिव्याप्तेः वारणम् अतः एतावतेन पूर्वार्धेन जातेः व्यावृत्तिः पुनः आधेयश्च क्रियाजश्च इत्यनेन क्रियायाः व्यावृत्तिः असत्त्वप्रकृतिरित्यनेन द्रव्यस्य व्यावृत्तिः आहत एतावदेन किम् आगतं पुनः तत्र किमुक्तं समवेतत्वात् किमर्थमिति तत्र उक्तं साक्षात् समवेतत्वाभावात् अभावपदार्थस्य निराशः इति कृत्वा समवेतत्वं समवेतत्वम् एवञ्च आधेयापि अस्ति अक्रियजः अपि अस्ति भिन्नद्रव्येषु वर्तते परवतिष्ठति अपैति अस्ति परन्तु किमस्ति असत्त्वप्रकृतिकः अस्ति वा नास्ति असत्त्वप्रकृतिकः अपि अस्ति परन्तु समवेतः नास्ति अधर्मं तत्र तदपि कथम् अस्ति तर्हि इदानीं चिन्तयन्तु अनेन विशेषणेनैव वारणं भविष्यति खलु तस्य क्रियायाः जातेः कथं द्रव्यभिन्नत्वमस्ति सर्वथा इदानीं द्रव्यभिन्ने असत्त्वप्रकृतिर्नाम किं द्रव्यभिन्नत्वमिति द्रव्यस्वभावः द्रव्यभिन्नं द्रव्यभिन्नः क्रियास्ति वा नास्ति एवं भिन्नेषु गच्छेत् लक्षणं नैव पुनः इदानीं किं कृतमस्ति भिन्नेषु लक्षणं गच्छेत् द्रव्येतरे गच्छेत् अनेन कथं व्यावृत्तिः चेत् एवं तदेव तत् चिन्त्यते इदानीं सार्थक्यमस्ति किन्तु इदानीं द्रव्यभिन्नत्वमपि उक्तं द्रव्यभिन्नत्वं यदि उच्यते चेत् तावदैव एतेषां वारणमपि भविष्यति द्रव्यभिन्नत्वं तु द्रव्यभिन्नत्वम् अपेक्षितं क्रियायां द्रव्यभिन्नत्वं नास्ति अस्ति तर्हि तद्वारणाय यानि विशेषणानि उपात्तानि पूर्वार्धे तस्य आवश्यकता कथं इदानीम् अस्माकं एकमेकं कथयतु केवलं कथनेन एकमेव कथं नास्ति इदानीं कथं विशेषणं किमस्ति सत्तायाः इदानीं जातेः तत्र सत्ता द्रव्यभिन्ना वर्तते गोत्वं द्रव्यभिन्नं वर्तते क्रियापि द्रव्यभिन्ना वर्तते अभावः द्रव्यभिन्ना वर्तते विशेषणभिन्ना वर्तते सर्वत्र तु गच्छति द्रव्यभिन्नता केवलं द्रव्यस्यैव खलु व्याप्तिः द्रव्येतराणां तदेव तेषां एवञ्च अन्तिमे तावत् विशेषपदार्थस्यापि व्यावृत्तये तत्र उक्तं विशेषभिन्नत्वमपि वक्तव्यं किमर्थं जातिभिन्नत्वे सति क्रियाभिन्नत्वे सति द्रव्यभिन्नत्वे सति विशेषभिन्नत्वे सति समवेतत्वं विशेषीदानीम् अतिव्याप्तिः अस्ति तो समवायविशेषः कुत्र तिष्ठति नित्यद्रव्ये किं लिखितमस्ति विशेषा व्यावर्तकाः नित्यद्रव्यवर्तया अनन्ताः यदा अस्माकं पृथिव्याः परमाणु जलीयपरमाणोः भिन्नं कथमस्ति विशेषाश्रयः विशेषं किं करोति विशेषपदार्थः व्यावर्तयति अथवा तत्र पृथिवी गताः ये परमाणवः सन्ति पृथिवीरूपाः ये सन्ति तेषां कथं व्यावृत्तिः स्यात् परमाणूनां परस्पर तदानीं किं कर्तव्यं विशेषेण अतः एकः विलक्षणः विशेषपदार्थः तार्किकैः अङ्गीक्रियते यद्यपि बहुत्र तार्किकैरपि खण्ड्यते स्वभावविशेषः आश्रयणीयः स्वभावविशेषाय एवञ्च एका तत्र अन्तिमे किम् उक्तं पङ्क्तिः आकडारादेकासंज्ञेति सूत्रे यद् गुणस्य लक्षणमुक्तं समासकृदन्त तद्धितान्ताव्यय सर्वनामजातिसंख्यासंज्ञा शब्दव्यतिरिक्तम् अर्थवच्छब्दस्वरूपं गुणवचनसंज्ञं भवति तत्र संख्याशब्द इति तत्र उपात्तम् अस्ति एवञ्च किमर्थं लक्षणे निवेशनीयमिति इत्युक्ते
यदि कश्चन एवम् आशंकते यत् कुत्रचित् वोतो गुणवचनादित्यस्मिन् सूत्रे भाष्यकारैः एवं तत्र लक्षणम् उक्तम् आकडारादेकादित्यत्र तु एतावता पङ्क्ति उक्ता कथं किं समन्वयः इति चेत् तत्र उक्तम् इदं लक्षणम् इत्युक्ते आकडारादेका सूत्रस्थं यत् लक्षणं समासकृतन्तमिति तच्च लक्षणं प्रकृतसूत्रस्थस्य वोतो गुणवचनादिसूत्रस्थ भाष्यस्य उक्तस्य लक्षणस्य प्रपञ्चनपरं वेदितव्यमिति वक्तव्यम्। अत एव तत्र इदानीं किम् आगतं विस्तारे नाम व्याख्याने लक्षणे संख्याशब्द इति तत्र व्याख्याने दत्तमस्ति इति कृत्वा कश्चन एतस्मिन् श्लोकेन यद् आगतं यत् लक्षणं संख्याशब्द संख्याशब्द संख्यावृत्ति आदा संख्या भिन्नत्वं देयं शब्दः अपि संख्याशब्द नाम जाति संख्या शब्द भिन्नम् अर्थवत् शब्दः इदानीं शब्दागुणात् नैयायिकरीत्या अत्र शब्दागुणः नास्ति तद् भिन्नत्वं देयम् इति तात्पर्यम्। अत एव तत्र समवेतत्वमपि विशेषभिन्नत्वमपि संख्याशब्दभिन्नत्वमपि वक्तव्यं। तर्हि आहत्य तदेव द्रव्यमात्रवृत्तित्वे सति अथवा विशिष्टत्वे सति भिन्नजातीयद्रव्यवृत्तित्वे सति उत्पाद्यत्वानुपाद्यत्वान्यतरत्वविशिष्टत्वे सति द्रव्यभिन्नत्वे सति पुनः विशेषभिन्नत्वे सति संख्याशब्दभिन्नत्वे सति समवेतत्वं गुणस्य लक्षणम् इति एतावदेव तत्र वक्तव्यं। पुनः अग्रे तत्र अस्ति ऋजुपट्वादि शब्दानाम् उदाहरणं किं मृद्वी मृद्वी वोतो गुणवचनादिकं सूत्रमस्ति अत्र निच्छेदः कथमस्ति खलु वा उतः गुणवचनात् वा उतः गुणवचनात् उतः गुणवचनात् उतः गुणवचनात् किमस्ति वा वोतो गुणवचनात् तर्हि वा उतः गुणवचनात् तर्हि निसर्गसूक्तं कथम् इति तत्र हसीचनेन शास्त्रेण कस्य भवति ऋत्वस्य ऋतुन्तरः विग्रहः कृता वा उतः गुणवचनात् विसर्गः कृतः तर्हि वा तदेव वा उत गसि विसर्गे रमेशिते अवसानः भवति खलु अवसाने नास्ति प्रक्रिया अवसानं नास्ति खरे अपि नास्ति तर्हि किं वक्तव्यं वा उतर् वा वक्तव्यं वा उतस् वा प्रक्रियायां परन्तु वा उतः इति कथं तदानीम् उत्तरं न भविष्यति विसर्गः उत्तरं न भवति कस्य भवति अदानीं किं वक्तव्यं तर्हि का स्थितिः वर्तते खलु वा उतर् गुणवचनात् तदानीं रेफस्य उक्त्वा तदानीं गुणः यतोहि अवसाने नास्ति इति कृत्वा कार्यावसानाभावात् विसर्गः न भविष्यति अतएव अस्माकं भ्रमः वर्तते वा अत्र विसर्गसहितः न विसर्गरहितः विकल्पात्मकः वा नास्ति अत्र षष्ठन्तमस्ति शब्दः पञ्चम्यन्तं तत्र पञ्चम्यन्ते किमस्ति प्रक्रियायां वा उतस् पूर्वम् उतस् गुणवचनात् पुनः ऋत्वे इदानीं तत्र अवसानभागे खर्यभागे विसर्गः न प्राप्नोति तदनन्तरं किं प्रवर्तते कारादेश उत्वे केन सूत्रेण आशिचैतन्येन इति सर्वैः ज्ञायते परन्तु इदानीं विसर्गस्य भवति ब्रह्म अतः बहु तत्र ध्यानं देयमस्ति अतः अहं कथयामि विसर्गस्य न भवति कदापि इदानीं विसर्गेव न भविष्यति विसर्गः भविष्यत्येव नैव कुतः निमित्तमेव नास्ति खरि नास्ति अवसानभावात् विसर्गः भविष्यत्येव नैव भविष्यति वा यदि वचनादिति नाङ्के तत्र इदानीं गुणवचनानि न विसर्जति न इदानीं केवलम् उतः इति अस्ति चेत् तदानीं तदा तु भविष्यति भाषितासि ततो भवत्येव अवसाने अस्माभिः यत् कृतं तस्मिन् खलु सूत्रे वाक्ये वचनादेव पदच्छेदकरणे तदानीं तु भवति न भवति पदच्छेदकरण अवस्थायां किं वा उतः गुणवचनानि प्रकरणे तच्छिदे अस्ति चिन्ता कास्ति यदा अवसाने तदानीं भवति आम् यदा अवसाने नास्ति तर्हि वयं पाणिनीयाः किं वाक्यमस्ति विनाशोन्मुखं पाणिनीयाः
तत्र इदं कार्यं न कुर्वन्ति प्राणिनः। तर्हि इदानीम् अवसानः अथवा खर् इति अस्माकं निमित्तभूतः। तस्य इदानीं गुणवचनयोगे भविष्यति निमित्तत्वम्। अतः किं न भविष्यति? विसर्गे न भविष्यति। किं न भविष्यति? विसर्गः। अतएव भवतु न। अत्र न तस्य इच्छा अस्ति। चाणक्यमहोदय प्रश्नः एकः करणीयः अस्ति। चाणक्यमहोदय गुणवचनः भूतो गुणवचनात् गुणशब्दः आगच्छति तस्य का अर्थः पृच्छतु। गुणशब्दः आगच्छति तस्य का अर्थः? तत्र तदेव पारिभाषिकं। हाँ तत्र इमं प्रतिपादितं तत् बोधयतु मया तत्र गुण इति शब्देन भगवता भाषिकता पृथक्तया पारिभाषिकं गुणं तत्र उक्तमस्ति। गुणशब्दः गुणः पारिभाषिकः गुणः कः तत् कीदृशः पारिभाषिकः गुणः? तत्र सत्त्वे निविशते इति पृथक् जातिषु दृश्यते आधेयश्चाक्रियादश्च स्वसत्त्वप्रकृतिः गुणः। स्वसत्त्वप्रकृतिर्गुणः एवं लिखितम्। गुणशब्दः नपुंसकलिङ्गे भवति भारते वा? विशेषानुसारेण चलेत् यदि आचार्य विचारः तदा भवितुम् अर्हति। तत्र अस्माभिः किमस्ति गुणशब्दः चतुर्विंशतिः गुणाः इति लिखितमस्ति तत्रापि। तत्र गुणः इति। हाँ अत्र इदानीम् अस्माकं